श्रीश्च ते लक्ष्मीश्च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण आनो भद्राः क्रतवो जन्तु विश्वतो दब्धासो अपरीता स उद्भिदाः देवानो जथा सद्भिर्वृद्धे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरेजूयतां देवानां गुमरातिरभिनो निवर्तताम् देवानां गुंसख्यामुपसे धीमावयन् देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहु महे वयम् पूखानो यथा मित्रमदितिं दक्षमस्त्रिधम् अजमणं वरुणगुं सोमव्रतेन नुवस्ताम् हरिः ओम युवासुवासा अपरिवीति आगात् स उश्रेयान् भवति जायमानः तन्धीरासः कवय उन्नयन्ति स्वाध्यो मनसा देवयन्तः पुरुष एवेदघुं सर्वं यद्भूतं जक्ष भाव्यम् उतामृतत्वस्ये नो जदन्ये नातिरोहति एतावानस्य महिमातो ध्यायांश्च पूरुखः पादोस्य विश्वा भूतानि त्रिपा दस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुखः पादोस्येह भवत्पुनः ततो विख्वं विक्रामत्सा शनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्माद् ज्ञात् सर्वभूताः संभृतं प्रेकदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद् ज्ञात् सर्वभूतरेचः सामानि जजीरे छन्दा गुंसि जजीरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो धृतिश्च जज्यो निरन्तर मृतं प्रजासु जस्मान्न अरेते किंचन कर्म क्रियते तन्मे मनः शिव संकल्पमस्तु हरिः ओम यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्मा शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ शान्तिः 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 ॐ।